ओम मनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रागिवीयप्रकरणस्य समापनं गतपाठे अभूत्। अस्य च षोडशः पाठः अन्तिमः पाठः गतपाठे सम्पन्नः। तस्मिन् पाठे तत्र वयं सर्वादौ वाबहूनां जातिपरिप्रश्ने डतमच इति सूत्रे तत्र व्याख्यायां विचारान् पठितवन्तः। तत्र आदौ तु अस्मिन् सूत्रे जातिपरिप्रश्ने गतसूत्रे च द्वयोः इति वचनं न कर्तव्यम् इति कैयटस्य भाष्य उक्तवार्तिकं प्रति स्वाशय अथवा स्वाभिप्राय प्रकटनम् अस्माभिः तत्र व्याख्यातुः वचसाम् अनुगुणं दृष्टं। मूले अपि दृष्टं जातिपरिप्रश्ने इति प्रत्याख्यातम् आकरे इति यद्यपि विगतपाठे एव अस्माभिः दृष्टम् आसीत्, परन्तु तत्र कथमः येषां पाचकः शूरो देवदत्तः इत्यत्र क्रियागुणसंज्ञाभिरपि निर्धारणे डतमच भवति इति तेन सह, नाम तत्पदद्वयं वैयर्थ्यं प्रतिपाद्य प्रकृते अस्माभिः सम्बन्धः स्थापितः। इत्थम् अन्यानि अपि उदाहरणानि अत्र सम्भवन्ति इति च दृष्टम्। ततः तत्र अनन्तरं तस्य उदाहरणानि दृष्टानि। कतमः भवतां कठः, यतमः ततमः, पक्षे यकः सकः इत्यपि भवति। नैव अकचः पक्षे यकः सकः, पुनः महाविभाषया च कः यः सः इत्यादीनि अपि रूपाणि तत्र सम्भवन्ति इति। डतरजपि भवति अस्मिन्नेव अर्थे इत्यपि तत्र प्रतिपादितम्। अतः कतरः इत्यपि भवति बहुषु निर्धारणे गम्यमाने। तदनन्तरम् एकाच्च प्राचाम् इति सूत्रं पठितम्। एकशब्दादपि एतौ उभौ भवतः निर्धारणे अनयोः एकतरः मैत्रः, एकतमः मैत्रः वा इति, नाम येषाम् एकतमो मैत्रौ वा इति च उदाहरणं तत्र दृष्टम्, उदाहरणद्वयं दृष्टम्। ततः प्रकरणस्य अन्तिमं सूत्रं पठितम् अवक्षेपणे कन् इति। तत्र तस्य अर्थः दृष्टः यत् तत्र अवक्षेपणं नाम निन्दार्थे प्रयुज्यमानात् प्रातिपदिकात् तत्र कन् प्रत्ययः भवति स्वार्थे। तत्र विशेषः एषः दृष्टः यत् वैयाकरणकेन गर्वितः इत्यत्र, नाम येन इतरः, नाम तत् स्वयं कुत्सितं न भवति, व्याकरणं कुत्सितं न भवति। व्याकरणाध्ययनेन कश्चन यदि कुत्सितः जायते अहङ्कारादिना, वस्तुतः व्याकरणेन कुत्सितः न भवति, निन्दितः न भवति कोऽपि, परन्तु यदि अहङ्कारं करोति अथवा तस्य अधीतस्य ज्ञानस्य दुरुपयोगं करोति तदा तु सः कुत्सितः एव खलु। अतः तादृशे अर्थे अत्र अयं कन् विहितः। यः तु स्वयमेव कुत्सितः भवति तत्र तु कुत्सिते इत्यनेन एव प्रत्ययविधानम् अवगन्तव्यं भवति इति एतावन्तः विषयाः अस्माभिः गते पाठे पठिताः। समीचीनम्।
अयञ्च षोडशः पाठः गतप्रकरणस्य अन्तिमः पाठः प्रवृत्तः। अधुना तावत् अग्रिमं प्रकरणम् अस्माकं क्रमे अत्र आरब्धं भवति। तत्र प्रकृते प्रकरणस्य आरम्भे कथयति ग्रन्थकारः, अथ तद्धितेषु स्वार्थिकप्रकरणम् इति। नाम स्वार्थिकप्रकरणस्य अधुना अत्र आरम्भः भवति। यद्यपि इतः पूर्वमपि अस्माभिः स्वार्थिकप्रत्ययाः पठिताः वर्तन्ते, परन्तु इतः परम् अन्येपि नाम स्वार्थिकप्रत्ययाः सन्ति, ते एकप्रकरणतया अत्र सङ्कलिताः वर्तन्ते। ततश्च नाम गतप्रकरणे तत्र विशेषेण काधिकारः पठितः अस्माभिः। प्रागिवात् कः नाम इतः पूर्वं क इत्यस्य अधिकारः आसीत्। मध्ये क्वचित् अकच् क्वचित् तस्य च अपवादः कन् इत्यादयः अपि प्रवृत्ताः, तत्तत्प्रयोजनसम्बद्धाः। एवञ्च इदानीम् अग्रे प्रथमं सूत्रं वर्तते। नाम आदौ एव अस्य प्रकरणस्य प्रथमं सूत्रं वर्तते। व्याख्याता ततः पूर्वं कथयति, अथ तद्धिते स्वार्थिकप्रकरणं निरूप्यते। तद्धितेषु स्वार्थिकप्रकरणस्य निरूपणम् अधुना क्रियते इति। सूत्रं प्रथमं वर्तते, इवे प्रतिकृतौ इति। इवे इति सप्तम्यन्तं भवति। प्रतिकृतौ इत्यपि सप्तम्यन्तं भवति। तत्र अवक्षेपणे कन् अस्मात् सूत्रात् कन् इत्यनुवर्तते। तदेव व्याख्याता कथयति, कन् स्यादिति मूल्योक्तं खलु कन् स्यात्, यतः गतसूत्रेण सह सम्बन्धः अत्र वर्तते। अतः कथयति, अवक्षेपणे कन् इत्यतः तदनुवृत्तेरिति भावः, न ततः कन् अत्र अनुवर्तते इति। एतेन च सूत्रेण अस्य प्रकरणस्य प्रथमस्य पाठस्य आरम्भः अपि जातः वर्तते। ततः तत्र अग्रे कथयति व्याख्याता, इवार्थः उपमानत्वम् इति। इवार्थः उपमानत्वं भवति। उपमानार्थे विद्यमानं यदि किमपि प्रातिपदिकं भवति, तथा स्वार्थे कन् प्रत्ययः भवति। समीचीनं। कथयति अग्रे, तद्वति नाम उपमानवति वर्तमानप्रातिपदिकात् कन् स्यात् प्रकृतिभूते उपमेये इति। प्रकृति न प्रतिकृतिभूते उपमेये इति। अर्थात् उपमेयः अर्थात् प्रतिकृति नाम उपमेयः नैव सत्यं, तथापि वक्तुं शक्यते, परन्तु उपमेयः यः वर्तते सः प्रतिकृतिः यदि भवति तर्हि, प्रतिकृतिः नाम तदेव कस्यचित् काचित् मूर्तिः, प्रतिमा अथवा तदेव आकृतिविशेषः अथवा चित्रं, तद् अग्रे उदाहरणेषु इतोपि स्फुटीभविष्यति विषयः। सूत्रार्थः अत्रैव सम्यक्तया अवधारणीयः। यद्यपि विस्तरेण स्पष्टता अग्रेपि अस्माकं भविष्यत्येव उदाहरणेषु, तथापि सूत्रार्थः कथं लब्धः, प्रतिकृतिः नाम का, इवार्थः इत्यनेन नाम किं विवक्षितम् इति सर्वम् अत्रैव स्पष्टीकर्तव्यम्। एवं खलु? तर्हि उपमानवति वर्तमानात् प्रातिपदिकात् नाम उपमानार्थे विद्यते यत् प्रातिपदिकं, तस्मात् कन् प्रत्ययः स्यात्
प्रतिकृतिभूते उपमेये। यदि उपमेयः तत्र प्रतिमाभूतः अथवा प्रतिकृतिभूतः भवति तर्हि पश्यन्तु, एकः भवति वास्तविकः, अपरः भवति तस्य प्रतिकृतिरूपः। यथा शिवाजी महोदयः, तस्मिन् समये सः आसीत्, नाम यदा तस्य जीवनम् आसीत् तदा सः आसीत्। इदानीं वयं तस्य प्रतिकृतिः पश्यामः, तस्य मूर्तिः वा तस्य चित्रं वा, क्वचित् अश्वे स्थित्वा सः एवं हस्ते खड्गं स्वीकृत्य प्रहरन्निव प्रतिमासु दृश्यते, तद्वत् एवमेव सर्वत्रापि। अथवा कस्यापि पदार्थस्य प्रतिकृतिः भवितुम् अर्हति, प्रतिमा वा भवितुम् अर्हति, एवं खलु। उपमानस्य यत्र उपस्थितिः तत्र उपमेयोऽपि भवत्येव खलु। उपमेयं विना उपमानत्वस्य कल्पना कथम्? उपमानञ्च नाम किम् इति उपमानानि सामान्यवचनैः इत्यत्र अस्माभिः पठितम्। उपमेयञ्च नाम किम् इत्यपि अस्माभिः पठितम्। अतः उपमानार्थे विद्यमानात् प्रातिपदिकात् कन् भवति, परन्तु उपमेयः प्रतिकृतिभूतः भवेत्, साक्षात् न भवेत्। कश्चन देवदत्तः वर्तते, सः उपमेयः न भवेत्, परन्तु देवदत्तस्य या प्रतिकृतिः वर्तते सा तत्र उपमेयत्वेन स्वीक्रियमाणा स्यात् इति सूत्रार्थः सुष्ठु बुद्धौ स्थापनीयः। तर्हि अग्रे अभ्रमाय विषयो भवति। अस्तु, कथयति मृदादिनि, तदेव प्रतिकृतिः इत्यस्य विषयम् अर्थं कथयन्नस्ति व्याख्याता। मृदादिनिर्मिता प्रतिमा प्रतिकृतिः, मृत्तिकया वा पाषाणेन वा पदार्थान्तरेण वा प्लास्टिक् द्वारा वा अथवा कश्चन यः कोऽपि आधुनिकः धातुः वर्तते तेन वा निर्मिता या प्रतिमा भवति सा प्रतिकृतिः इत्युच्यते। एवं खलु। उदाह्रियते, सूत्रार्थः ज्ञातः। इदानीम् उदाहरणं पश्यामः। कथयति अश्वक इति। अश्वः इव प्रतिकृतिः अश्वकः इति कथयति। नाम अस्य अश्वकः इत्यस्य अर्थः कः तर्हि आहत्य? नाम उक्तमेव खलु, अश्व इव प्रतिकृतिः, नाम एषा या प्रतिकृतिः वर्तते सा प्रतिकृतिः अश्व इव वर्तते, एवं किल। इदानीम् अत्र उपमानवाचकः शब्दः वर्तते अश्व, एवं किल। तत्र अश्वस्य इव प्रतिकृतिः इति वयं कथयामः। अतः अश्व इति शब्दात् कनि सति अश्वक इति लभ्यते। किञ्च तदेव प्रतिकृतिभूते उपमेये, यदा उपमेयत्वं तत्र प्रतिकृतिभूतम् अत्र विवक्षितं भवति तदा। एवं किल। प्रतिकृतिः नाम तत्र तस्य काचित् प्रतिमा वर्तते, वा न वा? तर्हि अश्व इव प्रतिकृतिः अश्वकः इति उदाहरणं सिद्धं भवति। सम्यक्। अग्रे कथयति व्याख्याता अश्वक इति। ततः अग्रे प्रतिकृतेः स्त्रीत्वे अपि, एवं किल। स्वार्थिकाः प्रकृतितः लिङ्गवचनानि अतिवर्तन्ते इति पुल्लिङ्गत्वम्। अत्र प्रकृतिः या वर्तते, नाम अश्व इति प्रकृतिः, तस्य यल्लिङ्गं
तस्य एव लिङ्गं कन्नन्तस्यापि अत्र भविष्यति इति भावः। अतः अश्वकः इत्येव उच्यते। समीचीनं। तत्र प्रत्युदाहरणोच्यते प्रतिकृतौ किं गौरिव गवयः, एवं किल। तत्र प्रतिकृत्यर्थः गम्यमानः भवति यदि, तदा एव अयं प्रत्ययः भवति, इतरतः न भवति, अन्यथा न भवति, एवं किल। तत्र गौः इव गवयः इत्युच्यते। अत्र प्रकृतेः बोधः नास्ति, अतः गोशब्दात् कन् प्रत्ययोऽपि न भवति, एवं खलु। प्रकृते तु गवयः यः अस्ति सः स्वयमेव उपस्थितः वर्तते, तस्य प्रकृतेः तत्र विवक्षा नास्ति, एवं नैव प्रतिकृतिः भूतः अत्र गवयः नास्ति। तत्र बहुषु अर्थेषु अयं गवयः इति शब्दः प्रयुज्यते। अपप्रत्ययान्तः भवति गुं शब्दे एतस्मात् अपि सति, नाम कृतप्रत्ययः सः भवति, गवयः इति रूपं साध्यते। गु ततः गो ततः अपः अवशिष्यते इति। वने यः गौः चरति सः तादृशः वनगौः गवयः इत्युच्यते। बलभद्रः, महागन्धः इत्यादयः अपि पर्यायशब्दाः अस्य गवयशब्दस्य वर्तन्ते। विशेषार्थं तु तत्र कोशः द्रष्टव्यः, एवं किल। अतः प्रकृते गौः इव गोकः इति वक्तुं न शक्नुमः, अत्र न भविष्यत्येव, कन्न भविष्यत्येव। यतोहि प्रकृते उपमेयः यः वर्तते सः प्रकृतिभूतः नास्ति, मृदादिभिः निर्मितः नास्ति, सः स्वयमेव, सः साक्षादेव वर्तते। अतः एवं किल। अतः अश्वस्य इव प्रतिकृतिः, नाम एषा प्रतिकृतिः अश्ववत् वर्तते, तर्हि सा प्रतिकृतिः तु एवं किल उपमेयरूपा या वर्तते वा न वा, सा तु काचित् प्रतिमा। एषा प्रतिकृतिः अश्व इव वर्तते, प्रतिमा वर्तते, नाम साक्षात् अश्वः तत्र नास्ति इति भावः। प्रकृते साक्षात् गवयः स्वयमेव अस्ति इति कृत्वा कन् प्रत्ययः न भवति इति अत्रैव प्रत्युदाहरणं सम्यक्तया बुद्धौ संस्थाप्य अस्माभिः अवगन्तव्यम्। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं वयं पश्यामः। अग्रे सूत्रं वर्तते संज्ञायां च इति। सूत्रे द्वे पदे स्तः, संज्ञायाम् इति एकं, च इति च अपरम्। संज्ञायाम् इति सप्तम्यन्तं भवति, च इति अव्ययपदं भवति। प्रकृते तदेव इवे प्रतिकृतौ इत्यस्मात् इवे इत्यनुवर्तते, अवक्षेपणे कन् इत्यस्मात् कन् इत्यनुवर्तते, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येतेषां च अधिकाराः इति एते च अधिकाराः अत्र सम्बध्यन्ते। सम्यक्। ततः व्याख्याता किं कथयति पश्यामः। कनिति शेषः, सूत्रार्थे पश्यन्तु, मूले पश्यन्तु सूत्रार्थम्। इवार्थे कन् स्यात् समुदायश्चेत् संज्ञा इति।
उपमानार्थे विद्यमानात् प्रातिपदिकात् स्वार्थे कन् प्रत्ययः भवति। यदि प्रकृतिप्रत्ययोः समुदायद्वारा संज्ञायाः बोधः तत्र जायमानः भवति तर्हि तदेव अग्रे कथयन् अस्ति। प्रकृतिप्रत्ययसमुदायश्चेत् प्रकृत्यर्थसदृशस्य संज्ञा इत्यर्थः। नाम प्रकृत्यर्थः यः तत्सदृशस्य यदि संज्ञा तत्र गम्यमाना भवति इति कथयति। पूर्वसूत्रेण एव सिद्धे किमर्थम् इदम् इत्थ आह अप्रतिकृत्यर्थम् आरम्भः इति मूले उक्तं खलु। अप्रतिकृत्यर्थं पूर्वं तु प्रतिकृतौ एव उक्तं, परन्तु प्रकृते अप्रतिकृत्यर्थम् अयम् आरम्भः कृतः वर्तते इति। कथयति तथा च प्रतिकृतौ इति निवृत्तं, नाम तस्य निवृत्तिः भवति। इवे इति त्वनुवर्तते। इवे इत्यस्य अनुवृत्तिस्तु नितरां भवत्येव इति। सम्यक्। तदाह अश्वसदृशस्येति। मूले पश्यन्तु। अश्वसदृशस्य संज्ञा अश्वकः। तर्हि प्रकृते तदेव अश्वसदृशस्य संज्ञा अश्वकः। एतादृशे विग्रहे अश्वशब्दात् कन् भवति? नैव, विग्रहस्तु अश्वस्य इव प्रतिकृतिः। नैव, प्रतिकृतेः अर्थस्तु निवृत्तः। प्रतिकृतेः अर्थः न सम्बध्यते इत्युक्तं खलु। अतः तदेव किं कथयति, तथा च प्रतिकृतौ इति निवृत्तम् इत्युक्त्वा अग्रे उक्तवान् खलु अश्वसदृशस्येति। अश्वसदृशस्य संज्ञा नाम अश्वसदृशः कश्चन तस्य संज्ञा एषा वर्तते। प्रतिकृतेस्तु अर्थः एव अत्र नास्ति। अतः अश्व क अश्वकः, अश्वस्य इव अश्वकः, उष्ट्रस्य इव उष्ट्रकः, एवं रीत्या अत्र वक्तव्यम्। उदाहरणद्वयं साधनीयं। संज्ञा अस्ति काचित् कस्यचित्, अतः इदमुच्यते। कथयति अश्वसदृशोऽयम् अश्वसंज्ञकः इति बोधः। अयं बोधः अत्र जायते। अयं कश्चन अश्वसदृशः वर्तते, अश्वकसंज्ञकः, तस्य संज्ञा का वर्तते अश्वकः इति। अश्वः नास्ति, परन्तु अश्वसदृशः वर्तते। प्रतिकृतिभूतोऽपि नास्ति, यतः पूर्वमासीत् अश्व इव प्रतिकृतिः अश्वकः इत्युच्यते। काचित् प्रतिकृतिः प्रतिमा दृश्यते, सा अश्ववत् वर्तते, अतः सा प्रतिकृतिः अश्वकः इत्युक्तं। परन्तु अत्र तथा नास्ति। अत्र प्रतिकृतिः नास्ति, अन्यत् सर्वं समानम् अस्ति। अत्र तु कश्चन वर्तते, तस्य संज्ञा वर्तते, सः अश्वसदृशः वर्तते, अतः अश्वसंज्ञकः सः वर्तते इति भावः। समीचीनम् इति अस्ति अत्र विशेषः। संज्ञायामिति सूत्रं सम्यक् बुद्धं चेत्, अवगतं चेत्, अग्रिमं सूत्रम् अवगन्तुम् इतोपि सरलता तत्र भविष्यति। तत्र उच्यते, सूत्रमस्ति अग्रे लुम् मनुष्ये इति। सूत्रे द्वे पदे स्तः। लुपु इति प्रथमं पदं भवति, प्रथमान्तं पदं भवति। मनुष्ये इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं च भवति। सम्यक्। तत्र प्रकृते संज्ञायां नाम गतसूत्रात् संज्ञायाम् इति अनुवर्तते। किञ्च अवक्षेपणे कन् नैव, इवे प्रतिकृतौ इत्यस्मात् इवे इत्यनुवर्तते, अवक्षेपणे कन् इत्यस्मात् कन् इत्यनुवर्तते, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः, एतेषाञ्च अधिकाराः, एते च अधिकाराः अत्र सम्बध्यन्ते। कथ इति व्याख्याता संज्ञायां चेति विहितस्य इति।
मूले पश्यन्तु। संज्ञायाञ्च अधुनैव यत् सूत्रम् अस्माभिः पठितम्। इति विहितस्य कनः लुप् स्यात् मनुष्ये वाच्ये। एवं खलु। एतेन यः विधीयते कन् तेन मनुष्यः यदि वक्तव्यः अस्ति, मनुष्यार्थः यदि कथनीयः अस्ति, तर्हि तस्य लुबेव भवति इति। सम्यक्। अग्रे कथयति। न तु इवे प्रतिकृतौ इति विहितस्य मनुष्यस्य प्रकृतित्वासम्भवात् इति भावः। नैव। पुनः अर्धविरामं यावत् कः अभिप्रायः इति पश्यामः। न तु इवे प्रतिकृतौ इति विहितस्य, नाम संज्ञायाम् इत्यनेन विहितस्य एव कनः मनुष्यार्थे वक्तव्ये लुप् भवति। समीचीनम्। अन्यथा न भवति। नाम इवे प्रतिकृतौ इत्यनेन विहितस्य न भवति। कुतः? कारणं ददाति। मनुष्यस्य प्रतिकृतित्वासम्भवात्। मनुष्यार्थः विवक्षणीयः यदि, तर्हि मनुष्यस्तु मनुष्यः भवति, मनुष्यः प्रतिकृतिः भवति वा? न खलु। मनुष्यस्य अन्या काचित् प्रकृतिः भवितुम् अर्हति, परन्तु सः अर्थः एव अत्र न विवक्षितः खलु। अत्र तु साक्षात् मनुष्यः अपेक्षितः अस्ति। अतः इवे प्रतिकृतौ इत्यनेन विहितस्य लुप् एतेन न भवति। संज्ञायाञ्च इत्यनेन विहितस्य अत्र लुप् भवति इति भावः। समीचीनं। कथयति चञ्चा इव मनुष्यः। चञ्चा इत्युदाहरणं वक्ष्यन् चञ्चा शब्दं व्याचष्टे। नाम चञ्चा इव मनुष्यः, चञ्चा इति अग्रे कथयिष्यते, परन्तु चञ्चा शब्दस्य अर्थः कः इति कथयति। चञ्चा तृणमयः पुमान् इति मूले पश्यन्तु। चञ्चा तृणमयः पुमान्, एवं किल। नाम तृणमयः यः भवति पुमान्, सः चञ्चा इत्युच्यते। तृणैः निर्मितः यः पुरुषः, सः चञ्चा इत्युच्यते। कथयति चञ्चातुल्यः मनुष्यः अयं चञ्चासंज्ञकः इत्यर्थः। तर्हि प्रकृते चञ्चा इव इति विग्रहः कर्तव्यः। एवं खलु। चञ्चा तृणैः निर्मितः पुरुषः, यथा एतद् भवति खलु। वयं विजयदशमी पर्वणः आचरणं कुर्मः, तर्हि ग्रामेषु तत्र रावणस्य राक्षसानां च तृणैः नाम तत्र एका प्रतिकृतिः निर्मीयते। तत्र अग्निना तस्य ज्वालनं कुर्मः, तस्य दाहं विनाशं कुर्मः। एवं किल। अतः तत्र तन्नाम तत्तुल्यः चञ्चातुल्यः यः मनुष्यः, सः अपि चञ्चा एव भवति। तर्हि प्रकृते तदेव संज्ञायाञ्च इत्यनेन कन् भवति, तस्य कनः लुम् मनुष्ये इत्यनेन लुप् भवति, तावदेव। चञ्चा इत्येव अवशिष्यते। तर्हि निष्पन्नं यद्रूपं तेन प्रतिकृतिः न, प्रतिकृतेः अर्थः नाम एषा प्रतिकृतिः इति अर्थः न ग्राह्यः, परन्तु कश्चन वर्तते जनः, मनुष्यः, तस्य नाम अत्र चञ्चा इति भवति। तत्र कनः लुप्। सम्यक्। चञ्चा इव प्रतिकृतिः इति यदि कथयामः तदा तु कदाचित् कन् स्यादपि तत्र, परन्तु तत्र प्रतिकृतेः अर्थः न विवक्षितः वर्तते इति अस्माभिः अवधानं कर्तव्यम्। समीचीनं। ततः अन्यदपि उदाहरणं वर्ध्रिका इति उदाहरणं दत्तं वर्तते।
व्याख्याता कथयति वर्ध्रिका चर्ममयी प्रतिकृतिः। चर्मणः सकाशात् आगता अथवा चर्मणा निर्मिता काचित् प्रतिकृतिः भवति वर्ध्रिका इति। तत्तुल्यः मनुष्यः अयं वर्ध्रिका संज्ञकः इत्यर्थः। तर्हि प्रकृतेऽपि वर्ध्रिका शब्दात् संज्ञायां कन् इत्यनेन सूत्रेण कन् प्रत्ययः विधीयते। कनि सति तस्य कनः तत्र लोपं कुर्मः लुम् मनुष्ये इत्यनेन, यतोहि मनुष्यार्थः अत्र गम्यमानः भवति। अतः चञ्चा इत्येव लभ्यते। कथयति लुपि युक्तवत्वात् स्त्रीत्वं। लुपि युक्तवद् व्यक्तिवचने, युक्तवत् अर्थात् प्रकृतिवदेव व्यक्तिवचने अपि भवतः। अतः चञ्चा वर्धिका इति स्त्रीलिङ्गे एव भवति इति कथयति। वचनं तु विशेष्यवदेव। वचनम् इति तु विशेष्यवदेव भवति। कुतः? हरितक्यादिषु व्यक्तिः इति पूर्वं पठितम् अस्ति अस्माभिः वार्तिकम्। हरितक्यादिषु व्यक्तिः एव प्रकृतिवद् भवति, युक्तवद् भवति। वचनं न। अतः विशेष्यस्य यद्वचनं भविष्यति तदेव वचनमत्र ग्राह्यम् इति पूर्वम् अस्माभिः लुम् मनुष्ये इति प्रपञ्चनवेलायां विस्तरेण पठितं वर्तते। कथयति तेन चञ्चे इव मनुष्यौ इत्यत्र चञ्चा इति न भवति। हरितक्यादिषु व्यक्तिरेव तत्र प्रकृतिवद् भवति, युक्तवद् भवति इति कृत्वा चञ्चे इव मनुष्यौ इत्यस्मिन् अर्थे चञ्चा न भवति, अथवा चञ्चे इत्येव भवति। चञ्चाः इव मनुष्याः इति यदि कथयामः तर्हि तत्र चञ्चा इति न भवति, परन्तु चञ्चाः बहुवचने इत्येव प्रयोगः भविष्यति इत्यर्थः। समीचीनम्। इति लुम् मनुष्ये इति सूत्रे कश्चन विशेषः भवति। इदानीं तत्र अग्रिमं वयं सूत्रं पठामः। जीविकार्थे चापण्ये इत्यस्ति। जीविकार्थे सप्तम्यन्तम् इदं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। अपण्ये इति सप्तम्यन्तं पदं भवति। तत्र जीविकायै इदं जीविकार्थं, तस्मिन् जीविकार्थे जीवनाय या वृत्तिः अथवा यत् कार्यविशेषः, यः वृत्तिविशेषः क्रियते सा जीविका इत्युच्यते। एवं खलु? ततः न पण्यम् अपण्यं तस्मिन् अपण्ये इति। प्रकृते लुम् मनुष्ये इत्येतस्मात् लुप् इत्यनुवर्तते। मनुष्ये इत्यस्यापि ततः एव अनुवर्तनं भवति। इवे प्रतिकृतौ इत्यस्मात् इवे अवक्षेपणे कन् इत्यस्मात् कन् प्रत्ययः परश्च ज्ञाप्रातिपदिकात् स्थिताः। एते च अधिकाराः अत्र लभ्यन्ते। महाविभाषायाः तु सम्बन्धः सर्वत्र तद्धितेषु भवत्येव। समीचीनं। किं कथयति व्याख्याता पश्यामः। पण्यं विक्रियमाणं क्षन्तव्यः। पण्यं विक्रियमाणं नाम यस्य विक्रयणं क्रियमाणं भवति तत् पण्यं भवति। तदाह अविक्रियमाणम् इति मूले पश्यन्तु। जीविकार्थं यत् अविक्रियमाणं तस्मिन् वाच्ये कनो लुप् स्यात्। एवं किल? जीविकार्थं यद् नाम जीविकार्थं यस्य विक्रयणं न क्रियते तादृशं यदा विवक्षितं भवति तदा कनः लुप् स्यात्। कनः लुप् इति प्रत्ययः भवति इति उदाह्रियते। किम्? तत्र वासुदेवः
नाम वासुदेवतुल्या जीविकार्थः अविक्रेया प्रतिकृतिः इत्यर्थः। वासुदेवः श्रीकृष्णः, वसुदेवस्य अपत्यं पुमान्। तत्तुल्या जीविकार्थः अविक्रेया प्रतिकृतिः, नाम जीविकार्थं तस्य काचित् प्रतिकृतिः वर्तते, सा च अविक्रेया वर्तते। एवं खलु यथा अद्यत्वे कुर्वन्ति खलु बहवः तत्र विशिष्टं गृहं तादृशं निर्मान्ति, तत्र आश्चर्यजनकं किमपि स्थापयन्ति। यथा अमिताभबच्चनः वर्तते, अद्यत्वे महानायकः श्रूयते लोके। केचन तस्य तथा प्रतिकृति निर्मान्ति, तथा मूर्तिं प्रतिमां च निर्मान्ति। एषः वास्तविकः अमिताभबच्चन एव वर्तते। अधुना तु तथा कौशलम् अस्ति, एषः नाम एषा प्रतिकृतिः मांसस्य वा पाषाणस्य वा इत्येव वक्तुं न शक्नुमः। तथा साक्षात् तद्वदेव तस्मिन् रूपं निवेशयन्ति। एवं रीत्या प्रतिकृतिः निर्माय प्रदर्शनाय स्थापयन्ति। तत्र प्रदर्शनाय एव धनं स्वीकुर्वन्ति, वा न वा? आगच्छन्तु, वयं विशिष्टं दर्शयामः, अतः धनं यच्छन्तु, पश्यन्तु, गच्छन्तु, एवं जीविकां चालयन्ति। एवमेव अस्माकं महानायकाः ये आसन्, श्रीकृष्णादयः, तेषां यदा जीवनं प्रवृत्तं, तेषां जीवनानन्तरं तेषामपि तावती प्रसिद्धिः जाता, जनैः तेषां प्रतिकृतेः निर्माणम् आरब्धं, मूर्तीनां निर्माणम् आरब्धं। मूर्तीनां निर्माणं कृत्वा स्थापयन्ति स्वगृहे, अथवा क्वचित् तत्र प्रदर्शिनीं निर्मान्ति, गृहविशेषं निर्मान्ति, तत्र स्थापयन्ति, जनान् वदन्ति पश्यन्तु श्रीकृष्णः एतादृशः आसीत्, पश्यन्तु एतम्, अतः धनं यच्छन्तु, दृष्ट्वा गच्छन्तु। तदेव अत्र कथयति किं, वासुदेवतुल्या जीविकार्थः अविक्रेया प्रतिकृतिः। नाम तस्य प्रतिकृतिः नाम वासुदेवस्य या वर्तते सा जीविकार्थः वर्तते। नाम जनेभ्यः दर्शयित्वा धनं स्वीकरिष्यामि, मम च जीवनं चलिष्यति, मम च जीविका आगमिष्यति, अतः एषा प्रतिकृतिः मम एव भवति, अहं विक्रयणं न करोमि। नाम एषा विक्रेया प्रतिकृतिः नास्ति। यतः विक्रयणं कृतं चेत् कति दिनानि वा मम आजीविका प्रचलिष्यति। प्रतिमा अस्ति, जनान् दर्शयन् भविष्यामि, तर्हि तु मम आजीविका प्रचलिष्यति। एवं किल, विक्रेया प्रतिकृतिः इत्यर्थः। कथयति अग्रे, एवं शिव इत्यादि। शिवः, स्कन्दः, एवं शिवः कश्चन प्रसिद्धः योगी, महाराजा, कैलासपर्वतस्य महाराजः, व्याकरणवेदादीनां ज्ञाता, प्रकाण्डपण्डितः, व्याकरणवेदादीनाम् उपदेशकः। केचन जनाः तस्यापि तदेव प्रतिकृतिं निर्माय पश्यन्तु अत्र शिवः अस्ति, धनं स्वीकुर्वन्ति। शिवतुल्या जीविकार्थः अविक्रेया प्रतिकृतिः। एवं विग्रहः अत्रापि कर्तव्यः शिवशब्दात्, तदेव कन् प्रत्ययः भवति, तस्य जीविकार्थे चापण्ये, अपण्यम् इदं वर्तते, परन्तु जीविकार्थे वर्तते इति कृत्वा अत्र लोपः भवति। गत उदाहरणे अपि तद्वदेव तदेव वासुदेवतुल्या जीविकार्थः अविक्रियया प्रतिकृतिः इति अर्थे वासुदेवशब्दात् तत्रापि कन् भवति, तस्य नाम इवे प्रतिकृतौ इत्यनेन एव कन् भवति, तस्य जीविकार्थे चापण्ये इत्यनेन लुप् भवति इति भावः। अतः शिवः, स्कन्दः,
स्कन्दः शिवस्य एव पुत्रस्य कार्तिकेयस्य नामान्तरं भवति। अतः स्कन्दतुल्या जीविकार्था अविक्रेया प्रतिकृतिः इति तत्र विग्रहः क्रियते। अत्रापि प्रतिकृतौ इत्यनेन कनिसति तस्य लुप् एतेन सूत्रेण भवति। शिवः स्कन्दः इत्यादीनि रूपाणि इमानि सर्वाणि अपि सिद्ध्यन्ति। एवं खलु। अग्रे कथयति, कथं प्रतिकृतेः अविक्रेयायाः जीविकार्थत्वम् इत्यत आह। नाम स्पष्टीकुर्वन्नस्ति विषयं। नाम प्रतिकृतिः या अस्ति सा तस्याः विक्रयणं न क्रियते, तथापि नाम विक्रयणम् अकृत्वा एव कथं जीविकार्थत्वं भवति, नाम जीविका कथं सम्भवति। विक्रयणमपि नास्ति तथापि जीविका प्रचलति इत्यतः किमाह देवलकानाम् इति मूले पश्यन्तु। देवलकानां जीविकार्थासु देवप्रतिकृतिषु इदम्। एवं खलु। तदेव कथयति, प्रतिमां गृहीत्वा भिक्षार्थं प्रतिगृहम् अटताम् इत्यर्थः। नाम अद्यत्वे अपि दृश्यते तथा। एकां मूर्तिं निर्मान्ति, जनेभ्यः दर्शयन्ति, धनं याचन्ते, भिक्षां याचन्ते, इदं कर्म कुर्वन्ति। ते देवलकाः भवन्ति ये एवं कुर्वन्ति। सम्यक् कथयति, तत्तद् आयतनेषु प्रतिष्ठितासु पूजार्थप्रतिमासु उत्तरसूत्रेण लुब्वक्ष्यते। तद्दु अग्रिमः विषयः। नाम तत्तद् आयतनेषु प्रतिष्ठितासु तत्र पूजार्थप्रतिमासु नाम प्रतिष्ठितासु नाम स्थापितासु। एवं किल। आयतनं नाम तत्र स्थानविशेषः। यज्ञस्थानविशेषः इति कथयति एषः अस्माकं सप्तकल्पद्रुमकारः। यद्यपि इदं प्रचलनं वैदिककालात् परं, महाभारतकालात् परम् इदम् आरब्धं। प्रतिकृतेः आलम्बनं, मूर्तेः आलम्बनं। वैदिककाले तु इदं नासीत् इति अभिप्रयन्ति केचन आसीत् इति च अभिप्रयन्ति केचन। अस्तु, तर्हि किं कथयति, तत्तदायतनेषु नाम स्थानविशेषेषु प्रतिष्ठितासु नाम स्थापितासु, नाम प्रकृष्टतया स्थापितासु पूजार्थप्रतिमासु उत्तरसूत्रेण लुपवक्ष्यते। तत्र तु लुपः अग्रे कथनं करिष्यते, परन्तु मूले या पङ्क्तिः अधुना प्रचलति तत्र स्पष्टता कृता किल। देवलकानां जीविकार्थासु देवप्रतिकृतिषु इदं। नाम प्रकृते तदपि उक्तं। नाम प्रतिमां गृहीत्वा भिक्षार्थं प्रतिगृहम् अटताम्। नाम देवलकाः के प्रतिमां स्वीकृत्य प्रतिगृहं गत्वा तत्र याचनां कुर्वन्ति, भिक्षां याचन्ते, ततः तेषाम् आजीविका अग्रे प्रचलति। तादृशाः देवलकाः। अतः जीविकार्थासु, जीविकया अर्थं यासां प्रतिकृतीनां तादृशाः इमाः जीविकार्थाः प्रतिकृतयः, देवप्रतिकृतयः। तेषु इदं लुप् विधानं प्रवर्तते इति भावः। अतः वासुदेवः, शिवः, स्कन्दः इत्यादीनि उदाहरणानि तत्र सिद्ध्यन्ति। सम्यक्। अग्रे उच्यते, हस्तिकान् विक्रीणीते इति। नाम प्रत्युदाहरणमुच्यमानं वर्तते। मूले पश्यन्तु, अपण्ये किं हस्तिकान् विक्रीणीते। एवं खलु। तर्हि प्रकृते तु नाम
हस्तिनः सन्ति तेषां प्रतिकृतिं निर्माय विक्रयणं करोति। अतः अत्र तु पण्यत्वम् अस्ति, पण्यत्वं गम्यमानम् अस्ति, नाम पण्यविषयः अत्र वर्तते, अपण्यविषयः नास्ति। अतः हस्तिन् इत्यस्मात् विहितः यः कप् प्रत्ययः, विहितः यः कन् प्रत्ययः, तस्य एतेन गतसूत्रेण जीविकार्थे चापण्ये इत्यनेन कनः लोपः भवितुं नार्हति। कुतः? अपण्यत्वं नास्ति, ते तु विक्रयणमेव कुर्वन्तः सन्ति। वा न वा? तदेव अग्रे उच्यते, जीविकार्थं हस्तितुल्यप्रतिकृतिः विक्रीणीते इत्यर्थः। हस्तितुल्यप्रतिकृतयः याः वर्तन्ते ताः विक्रीणीते, नाम तासां विक्रयणं करोति इति अर्थः अत्र ज्ञातः भवति। अग्रे कथयति, अत्र पण्यत्वप्रतीतेः कनो न लुक् तदुक्तमेव। कथयति, संज्ञायाम् इति च विहितस्य नायन् लुप्। इतः पूर्वं कनो न लुक् इति उक्तं खलु, तत्र लुप् इत्येव वक्तव्यम्। एषः लेखनदोषः अथवा भ्रमवशात् इति जातं वर्तते, यतोहि लुकः प्रसङ्गः नास्ति, लुप एव प्रसङ्गः वर्तते। किं कथयति, संज्ञायाम् इति विहितस्य नायन् लुप्, नाम संज्ञायाम् इत्यनेन विधीयते यदि कश्चन कन्, तस्य तु अयं लुप् न भवति। किन्तु इवे प्रतिकृतौ इति विहितस्य एव, इवे प्रतिकृतौ इत्यनेन विहितस्य एव लुप् भवति इति कथयति। भाष्ये प्रतिकृतावेव एतदुदाहरणम्। भाष्ये प्रतिकृतावेव इदम् उदाहरणं तत्र प्रदत्तं वर्तते। किं? भाष्ये प्रतिकृतावेव एतदुदाहरणात्, नाम प्रतिकृत्यर्थे एव इदम् उदाहरणमत्र यत् प्रदत्तं वर्तते, अथवा यानि उदाहरणानि प्रदत्तानि वर्तन्ते, इमानि अथवा एतत्सदृशानि एव उदाहरणानि तत्र भाष्ये दृश्यन्ते इति। अतः इवे प्रतिकृतौ इत्यनेन सूत्रेण विहितस्य एव अयं लुप् भवति इति। संज्ञायाम् इत्यनेन विहितस्य तु अयं लुप् नास्ति। तत्र संज्ञायां विहितस्य इति जीविकार्थे चापण्ये इति गम्यते चेदपि, परन्तु जीविकार्थे चापण्ये इत्यस्य प्रवृत्तिः तत्र न स्यात्। कुतः न स्यात्? यतोहि तत्र संज्ञायां गम्यमानायां प्रतिकृतेः अर्थः न सम्बद्धः भवति। प्रतिकृतेः अर्थः सम्बद्धः न भवति यदि, तर्हि तत्र कश्चन मनुष्यसदृशः एव भवति अथवा मनुष्य एव भवति, प्रतिकृतिस्तु न भवति इति अस्माभिः पूर्वं ज्ञातमेव। आम्, यदि सः संज्ञाभूतः मनुष्यः एव अपण्यभूतः वर्तते, नाम जीविकार्थम् उपयुज्यमानः वर्तते, एवं खलु, तदा लोपस्य प्राप्तिः भवेत्, परन्तु तथा न भवति। यद्यपि अद्यत्वे तु लोके बहु किमपि भवति, परन्तु भाष्यस्वारस्येन इवे प्रतिकृतौ इति विहितस्य एव अयं लुप् भवति, संज्ञायाञ्च इत्यनेन विहितस्य न भवति इति। यतः भाष्ये प्रतिकृतौ एव अस्य उदाहरणानि दृश्यन्ते। कस्य? लुप् मनुष्ये। अप्रतिकृतप्रसङ्गे अस्य उदाहरणानि न दृश्यन्ते इति भावः। कथयति, पठन्ति च अभियुक्ताः, केचन अभियुक्ताः इत्थं पठन्ति। कथं पठन्ति? रामं सीतां लक्ष्मणं जीविकार्थे विक्रीणीते यो नरस्तञ्च धिक् धिक्, अस्मिन् पद्ये योपशब्दं न वेत्ति व्यर्थप्रज्ञं पण्डितं तञ्च धिक् धिक्। एवं खलु, नाम रामं सीतां लक्ष्मणं जीविकार्थे, नाम जीविकायाः निष्पादनाय यः विक्रीणीते, विक्रयणमेव करोति, यः नरः सः, नाम तं च धिक् धिक्, नाम तस्य कृते धिक्कारः वर्तते, तं धिक् वर्तते इति यत् पद्यं वर्तते
तत्र अपशब्दं यः न वेत्ति, नाम प्रथमा या पङ्क्तिः वर्तते खलु, तत्र अपशब्दः केचन अपशब्दाः वर्तन्ते। अपशब्दं यः न वेत्ति व्यर्थप्रज्ञं पण्डितं च धिक् धिक्, नाम तस्य प्रज्ञा व्यर्था वर्तते। अतः तादृशं पण्डितं धिक् इति, तस्य पाण्डित्यं व्यर्थं। तर्हि पश्यन्तु, अस्माकं सविधे इदं चेलेञ्ज् अस्ति। अधुना अस्माभिः अन्वेष्टव्यम्, अत्र अपशब्दः कः अस्ति, अन्यथा वयं पण्डिताः अथवा पाण्डित्यस्य प्राप्त्यर्थं यतमानः अस्माकं जीवनं व्यर्थम्, अथवा अस्मान् धिक् इति व्याख्याता अस्माकं कृते चेलेञ्ज् कुर्वन् अस्ति। अपशब्दः कः इति तु न कथितवान् चतुरः। अतः अपशब्दः न उक्तमस्ति अग्रे, परन्तु अभिप्रायः ग्राह्यः। किं, कथं समाधानं कथयति अग्रे। अत्र रामादिशब्दाः प्रतिकृतिषु वर्तन्ते, एवं खलु। राम, सीता, लक्ष्मण एते शब्दाः प्रतिकृत्यर्थे वर्तन्ते, वा न? तासाञ्चात्र पण्यतया, तेषामिति वक्तव्यमिति खलु। न न न, सम्यक् एव, प्रतिकृतीनाम् इति भावः। तासां प्रतिकृतीनाञ्च अत्र पण्यतया कनः लुप् दुर्लभः, वा न वा? कथयति इति रामसीता लक्ष्मणशब्दानाम् अपशब्दत्वम् इत्याशयः। एवं किल, रामादिशब्दाः प्रतिकृतिषु वर्तन्ते इत्येकम् उक्तम्, वा न वा? तासां च अत्र, नाम प्रतिकृतीनां च अत्र पण्यतया, नाम पण्यत्वं नाम विक्रीयमाणतया। कनः लुप् दुर्लभः, नाम कनः लुप् न भवेत् खलु। यतः अपण्ये अर्थे गम्यमाने एव कनः लुक् भवति। अत्र तु विक्रयणमेव कश्चन कुर्वन्नस्ति अस्मिन् पदे। अतः अत्र प्रयुक्तानि इमानि पदानि, रामं, सीतां, लक्ष्मणम् इमानि पदानि असाधुपदानि। रामकं, सीताकं, लक्ष्मणकम् इति किमपि वक्तव्यं, तदेव कथयन्नस्ति। नाम कनो लुप् दुर्लभः इति रामसीतालक्ष्मणशब्दानाम् अपशब्दत्वं, नाम एतेषाम् अत्र अपशब्दत्वं वर्तते। अतः रामं, सीतां, लक्ष्मणम् इति साक्षात् न प्रयोक्तव्यं। रामकम् इत्यादयः कन्युक्ताः प्रयोगाः अत्र प्रयोक्तव्याः, यतोहि प्रकृते पण्यत्वं गम्यमानं वर्तते। लुप् तु अपण्ये इत्युक्तं, जीविकार्थे चापण्ये इत्युक्तम् इति भावः। अतः पाणिनीयम् अविज्ञाय एवम् इदं पद्यं साधु वर्तते, अतः शक्यते इति यः कथयति सः व्यर्थप्रज्ञः पण्डितः, मूर्खः, तेन सम्यक् शास्त्रं नाधीतम् इति, तस्य प्रज्ञा एव व्यर्था इति भावः। एवं किल। परन्तु कदाचित् वास्तविकता एषा जायेत लोके, तदा इदं पद्यं शुद्धं, वा न वा? नाम कश्चन विक्रयणं न करोति यदि, परन्तु विक्रीणीते इति पद्ये साक्षादेव उक्तं खलु, अतः न युज्यते। इति भावः। अस्तु, इति एतावान् विशेषः अस्मिन् सूत्रे भवति जीविकार्थे चापण्ये। इदानीं वयम् अग्रिमं सूत्रम् अत्र प्रविशामः। नैव, ततः पूर्वं नैव सत्यम्, अग्रे एव सूत्रम्, अग्रिमं सूत्रमेव आरभ्यते। अधुना सूत्रं वर्तते देवपदादिभ्यश्च इति। सूत्रे द्वे पदे स्तः, देवपदादिभ्यः इत्येकं, च इति चापरं। देवपदादिभ्यः इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति। तत्र देवपथः आदिः येषां ते देवपथादयः,
एभ्यः देवपथादिभ्यः इत्येवं विग्रहः क्रियते। पञ्चम्यन्तमिदं पदं भवति, च इति अव्ययं च भवति। प्रकृते लुङ् मनुष्ये एतस्मात् लुप् इत्यनुवर्तते, इवे प्रतिकृतौ इत्यस्मात् इवे इत्यनुवर्तते, प्रतिकृतौ इति च अवक्षेपणे कन् इत्यस्मात् कन् इत्यनुवर्तते, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येते च अधिकाराः अत्र सम्बध्यन्ते। समीचीनम्। सूत्रार्थः द्रष्टव्यः वर्तते। व्याख्याता कथयति शेषपूर्णमिदं, मूले उक्तं खलु कनो लुप् स्यात्, व्याख्यात्रा च तत्र इङ्गितं कृतं कनो लुप् स्यादिति। शेषपूर्णम् इदं कथयति इवे प्रतिकृतौ इति विहितस्य देवपथादिभ्यः परस्य कनो लुप् स्यात् इति यावत् नाम इति एवं रीत्या सूत्रार्थः अत्र ज्ञेयः। उदाहरणानि साधनीयानि, परन्तु ततः पूर्वम् अस्मिन् गणे के शब्दाः पठिताः इति भगवता पाणिनिना रचितं गणपाठं सकृत् पश्यामः। देवपथ, हंसपथ, वारिपथ, रथपथ, स्थलपथ, कारिपथ, अजपथ, शतपथ, शङ्कुपथ, सिन्धुपथ, सिद्धगति, उष्ट्रग्रीव, वामरज्जु, हस्त, इन्द्र, दण्ड, पुष्प, मत्स्य इति एतावन्तः शब्दाः अस्मिन् गणे वर्तन्ते। समीचीनं। सूत्रार्थः ज्ञातः, गणपाठः पठितः। उदाहरणम् अधुना पश्यामः। कथयति देवपथ इति, देवानां पन्थाः देवपथः। सम्यक्। तत्प्रतिकृतिरित्यर्थः। देवानां पन्थः देवपथः इति खलु उच्यते। तर्हि देवपथस्य प्रतिकृतिः। सम्यक्। तर्हि देवपथ इति शब्दात् प्रकृते कन् इति प्रत्ययः भवति। केन? इवे प्रतिकृतौ, तस्य कनः लुप् भवति। अनव अग्रे हंसध्वजः, हंसपथः इति वर्तते अग्रे। हंसपथः, तर्हि तद् हंसानां पन्थाः, हंसपथः तत्प्रतिकृतिः इत्यपि तत्र योजनीयं। नाम प्रतिकृतेः अपि अर्थः अत्र अवगन्तव्यः। अतः हंस पथ इति शब्दात्, हंसपथ इति शब्दश्च कथं सिद्धः? अस्माभिः पूर्वं सूत्रं पठितमासीत् खलु, ऋक्पूरब्धूः पथामानक्षे, तेन अप्रत्ययः अत्र भवति, पेर्लोपः भवति इन् इत्यस्य। देवपथ हंसपथ, हंसपथ देवपथ इत्यादयः शब्दाः अकारान्ताः अत्र लभ्यन्ते, समासान्ताः। ततः कन् भवति इवे प्रतिकृतौ, तस्य च लुप् देवपथादिभ्यश्च इत्यनेन भवति। अतः हंसपथः। सम्यक्। मूले कथयति आकृतिगणोऽयं, अयम् आकृतिगणः वर्तते। एवं जातीयाः अन्ये शब्दाः अत्र अन्तर्भावयितुं शक्याः इति भावः। समीचीनं। ततः अग्रे कथयति व्याख्याता, अत्र वृत्तौ पठितम्, अर्थात् काशिकाग्रन्थे एकं पद्यम् अत्र पठितं वर्तते। किम्? अर्चासु पूजनार्थासु चित्रकर्मध्वजेषु च इवे प्रतिकृतौ लोपः कनो देवपथादिषु इति। एतं श्लोकं तत्र वयम् अग्रिमपाठे व्याख्यास्यामः। अग्रिमपाठे अस्य अर्थः अवलोकयिष्यते। अद्यतनपाठे तावत् एतावानेव विशेषः अत्र चर्च्यते। अत्रैव वयं मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य प्रथमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।